ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम्। शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते। अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम्। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठः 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम्। शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते। अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम्। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठः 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम्। शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते। अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम्। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठः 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम्। शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते। अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम्। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठः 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम्।
शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो नाकाले मरणं तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो नाकाले मरणं तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो नाकाले मरणं तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो नाकाले मरणं तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो नाकाले मरणं तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः
विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबल यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबल यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबल यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबल यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबल यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो
नाकाले मरणं तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणं तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणं तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणं तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणं तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः
यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम् शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो नाकाले मरणन्तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति
नास्ति तस्याप्यरिभयम्। ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते। ॐ नरवीर ठः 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम्। शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो। नाकाले मरणन्तस्य न च सर्पेण दृश्यते। अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम्। ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते। ॐ नरवीर ठः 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम्। शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो। नाकाले मरणन्तस्य न च सर्पेण दृश्यते। अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम्। ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते। ॐ नरवीर ठः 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम्। शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो। नाकाले मरणन्तस्य न च सर्पेण दृश्यते। अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम्। ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते। ॐ नरवीर ठः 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयम्। शाकिनीभूतवैताला राक्षसाः प्रभवन्ति नो। नाकाले मरणन्तस्य न च सर्पेण दृश्यते। अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम्। ॐ ह्रीं श्रीं घण्टाकर्णनमोऽस्तु ते। ॐ नरवीर ठः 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 स्वाहा।